विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्ताणुर्भूतादिर्निधिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा इष्टविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः। प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृत्तिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभव। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिस्रवाः। अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः। वेदो विद्विदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजतो जेता विश्वयोनिर्पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्रमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यः वपुः श्रीमान् मेयात्मा महदाध्रिकः। महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः। अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सङ्घातः सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तुतात्मा सुरारिः। गुरुर्गुरुर्तमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधि। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहं संवत्सको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधिग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुन्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। अजस्तेजो धृतिर्धरः प्रकाशात्मा प्रतापनः। दृढस्पष्टाक्षरो मन्त्रश्च। चन्द्राशुभ्रास्करद्युतिः। अमृतांशुद्भवो भानुः ससविन्दुसुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगाद्वर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजेत्। इष्टो विशिष्टशिष्टेष्ट शिखिण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः। अच्युतः प्रथितः प्राण प्राणदो वशवानुजः। अपानिधिरधिष्ठान प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः। अशोकस्तारणास्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महाधृर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् शमितञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मिताशनः। उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्ययसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धि परमस्पृष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गनेयो न्ययोन्ययः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवस्पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्ताणुः प्रमाणः बीजमव्ययम्। अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः। अनिर्विष्णः स्तविष्टो भूधर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामा समीहनः। यज्ञः इज्यो महीज्यश्च क्रतुः शतः शतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत्। मनोहरो जितक्रोधो वीरो बाहुर्विदारणः। स्वपनः स्ववशो व्यापी नैकात्मानेककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नकर्मो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सत्सच्चक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमी संवस्त सिंहो भूतः महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगभ्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृतमः सोमः पुरुजितः पुरुषोत्तमः। विनयो जयः सत्यसङ्गो दशार्हः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अभो निधिरन्तात्मा महोदधि संयोतकः। अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृताकृतः। महावराहो गोविन्दः सुषेणः कनकागदी। गुह्यो गम्भीरो गहनो गोप्तचक्रस्गदाधरः। वेद्याश्वाङ्गो जितः कृष्णो दृढः शङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुध। आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्प्रशः सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिशामा शामगः श्याम निर्वाणं भेखजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं। शुभाङ्गः शान्तिदस्त्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषक्प्रियः। अनिर्वर्ती निवर्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः। स्वक्षा स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः। विजेतात्मा विधेयात्मा शतकीर्तिच्छिन्नसंशयः। उदीर्णः सर्वचक्षुर्नीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकशोकनाशनः। अचिस्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमी निहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि। कामदेवा कामपाल कामी कान्ताकृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तभ्यस्तव प्रियः स्तोत्रं स्तुतिस्तोमारणप्रियः। पूर्णा पूर्णयिता पुण्यः पुण्यकीर्तिरनामयः। मनोवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतवासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शान्तमूर्तिशताननः। एकोनैकस्तवः कं किं यदत्तः पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदि। वीरः विषमः शून्यो धृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी तलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जेयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। नन्यग्रोधोद्दुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वः सप्तमेधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभन्निर्गुणोर्महान्। अनिर्धः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगीश्वः सर्वकामदः। आश्रमः श्रमणः सामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसङ्गो नियन्ता नियमो यमः। सत्त्ववानः सत्त्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायप्रियाहुर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगति ज्योतिः सुरुचिर्हुतविभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विष्णः सदामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योजितशासनः। शब्दातिङ्गशब्दशः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः शमिणावर। विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तः श्रीजितर्मन्युर्भयापः। चतुरग्रो गम्भीरात्मा विदुषो व्यादिशो दिशः। अनादिर्भुर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्माद्र भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः। प्रमाणं प्राणनिलयः प्राणः भृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिग। भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः। यज्ञान्तः कृद्यज्ञगुह्य मनन्नाम मनाद्ग एव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः। देवकीनन्दनस्त्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्य सर्वाप्रहरणायुधः। वनमाली गदी सारङ्गी शङ्खी चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्ताणुर्भूतादिर्निधिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयम्भू शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभु। विश्वकर्मा मनुस्त्वष्टा इष्टविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः। प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृत्तिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभव। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवाः। अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः। वेदो विद्विदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजतो जेता विश्वयोनिर्पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्रमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यः वपुः श्रीमान् मेयात्मा महदाध्रिकः। महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदिक्सिंहः सङ्घातः सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तुतात्मा सुरारिः। गुरुर्गुरुर्तमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधि। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवर्तात्मा संवृतः सम्प्रमर्दनः। अहं संवत्सको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधिग्विश्वभुग्विभुः। सद्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। अजस्तेजो धृतिर्धरः प्रकाशात्मा प्रतापनः। धृतस्पष्टाक्षरो मन्त्रश्चन्द्राशुभ्रास्करद्युतिः। अमृतांशुद्भवो भानुः ससविन्दुसुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः। युगादिकृद्युगाद्वर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजेत्। इष्टो विशिष्टशिष्टेष्ट शिखिण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः। अच्युतः प्रथितः प्राणः प्राणदो वशवानुजः। अपानिधिरधिष्ठानः प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः। अशोकस्तारणास्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महाधृर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मिताशनः। उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनुगुह। व्ययसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धि परमस्पृष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गनेयोऽन्ययोन्ययः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवस्पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्ताणुः प्रमाणः बीजमव्ययम्। अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः। अनिर्विष्णः स्तविष्टो भूधर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः। यज्ञः इज्यो महीज्यश्च क्रतुः शत्रः शतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरो बाहुर्विदारणः। स्वपनः स्ववशो व्यापी नैकात्मानेककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नकर्मो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सदसच्चक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमी संवस्त सिंहो भूता महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगव्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपौमृतमः सोमः पुरुजितः पुरुषोत्तमः। विनयो जयः सत्यसङ्गो दशार्हः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अभो निधिरन्तात्मा महोदधि संयोतकः। अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृताकृतः। महावराहो गोविन्दः सुषेणः कनकागति। गुह्यो गम्भीरो गहनो गोप्तचक्रस्गदाधरः। वेद्याश्वाङ्गो जितः कृष्णो दृढः शङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधा। आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्प्रशः सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिशामा शामगः श्याम निर्वाणं भेखजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं। शुभाङ्गः शान्तिदस्त्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिर्वर्ती निवर्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः सीमालोकत्रयाश्रयः। स्वक्षः स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः। विजेतात्मा विधेयात्मा शतकीर्तिछिन्नसंशयः। उदीर्णः सर्वचक्षुर्निशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकशोकनाशनः। अचिस्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमी निहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि। कामदेवः कामपालः कामी कान्ताकृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तभ्यस्तव प्रियः स्तोत्रं स्तुतिस्तोमारणप्रियः। पूर्णा पूर्णयिता पुण्य पुण्यकीर्तिरनामयः। मनोवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतवासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शान्तमूर्तिः शताननः। एकोनैकस्तव कं किं यदत्तः पदमुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदि। वीरः विषमः शून्यो धृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी तलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जेयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। नन्यग्रोधोद्दुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वः सप्तमेधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभन्निर्गुणोर्महान्। अनिर्धः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगी स्वसर्वकामदः। आश्रमः श्रमणः सामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसङ्गो नियन्ता नियमो यमः। सत्त्ववानः सत्त्विकः सत्यः सत्यधर्मपरायणः। अभिप्राय प्रियाहोर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगति ज्योतिः सुरुचिर्हुतविभुवो। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः। अनिर्विष्णा सदामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योजितशासनः। शब्दातिङ्गशब्दशः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः शमिणावरः। विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तः श्रीजितर्मन्युर्भयापः। चतुरग्रो गम्भीरात्मा विदुषो व्यादिशो दिशः। अनादिर्भुर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्माद्र भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासा प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः। प्रमाणं प्राणनिलयः प्राणः भृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिग। भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा। यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः। यज्ञान्तः कृद्यज्ञगुह्य मनन्नाम मनाद्ग एव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः। देवकीनन्दनस्त्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्य सर्वाप्रहरणायुधः। वनमाली गदी सारङ्गी शङ्खी चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्ताणुर्भूतादिर्निधिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा इष्टविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः। प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृत्तिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभव। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिस्रवाः। अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः। वेदो विद्विदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजतो जेता विश्वयोनिर्पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्रमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यः वपुः श्रीमान् मेयात्मा महदाध्रिकः। महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः। अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सङ्घातः सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तुतात्मा सुरारिः। गुरुर्गुरुर्तमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधि। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवर्तात्मा संवृतः सम्प्रमर्दनः। अहं संवत्सको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधिग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुन्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। अजस्तेजो धृतिर्धरः प्रकाशात्मा प्रतापनः। धृतस्पष्टाक्षरो मन्त्रश्चन्द्राशुभ्रास्करद्युतिः। अमृतांशुद्भवो भानुः ससविन्दुसुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगाद्वर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजेत्। इष्टो विशिष्टशिष्टेष्ट शिखिण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः। अच्युतः प्रथितः प्राणः प्राणदो वशवानुजः। अपानिधिरधिष्ठानः प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः। अशोकस्तारणास्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महाधृर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मिताशनः। उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्ययसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धि परमस्पृष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गनेयो न्ययोन्ययः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवस्पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्ताणुः प्रमाणः बीजमव्ययम्। अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः। अनिर्विष्णः स्तविष्टो भूधर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामा समीहनः। यज्ञः इज्यो महीज्यश्च क्रतुः शतः शतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरो बाहुर्विदारणः। स्वपनः स्ववशो व्यापी नैकात्मानेककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नकर्मो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सत्सच्चक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमी संवस्त सिंहो भूतः महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगभ्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृतमः सोमः पुरुजितः पुरुषोत्तमः। विनयो जयः सत्यसङ्गो दशार्हः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अभो निधिरन्तात्मा महोदधि संयोतकः। अजो महार्हः स्वभाप्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृताकृतः। महावराहो गोविन्दः सुषेणः कनकागदी। गुह्यो गम्भीरो गहनो गोप्तचक्रस्गदाधरः। वेद्याश्वाङ्गो जितः कृष्णो दृढः शङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुध। आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्प्रशः सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिशामा शामगः श्याम निर्वाणं भेखजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं। शुभाङ्गः शान्तिदस्त्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषक्प्रियः। अनिर्वर्ती निवर्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः सीमालोकत्रयाश्रयः। स्वक्षा स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः। विजेतात्मा विधेयात्मा शतकीर्तिच्छिन्नसंशयः। उदीर्णः सर्वचक्षुर्निशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकशोकनाशनः। अचिस्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमी निहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि। कामदेवा कामपाल कामी कान्ताकृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तभ्यस्तव प्रियः स्तोत्रं स्तुतिस्तोमारणप्रियः। पूर्णा पूर्णयिता पुण्यः पुण्यकीर्तिरनामयः। मनोवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतवासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो तृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शान्तमूर्तिशताननः। एकोनैकस्तवः कं किं यदत्तः पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदी। वीरः विषमः शून्यो धृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी तलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जेयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो। महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। नन्यग्रोधोदुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वः सप्तमेधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभन्निर्गुणोर्महान्। अनिर्धः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगीश्वः सर्वकामदः। आश्रमः श्रमणः सामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसङ्गो नियन्ता नियमो यमः। सत्त्ववानः सत्त्विकः सत्यः सत्यधर्मपरायणः। अभिप्राय प्रियाहुर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगति ज्योतिः सुरुचिर्हुतविभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विष्णः सदामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योजितशासनः। शब्दातिङ्गशब्दशः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः शमिणावर। विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तः श्रीजितर्मन्युर्भयापः। चतुरग्रो गम्भीरात्मा विदुषो व्यादिशो दिशः। अनादिर्भुर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्माद्र भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः। प्रमाणं प्राणनिलयः प्राणः भृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिग। भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः। यज्ञान्तः कृद्यज्ञगुह्य मनन्नाम मनाद्ग एव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः। देवकीनन्दनस्त्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वाप्रहरणायुधः। वनमाली गदी सारङ्गी शङ्खी चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्ताणुर्भूतादिर्निधिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयम्भू शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभु। विश्वकर्मा मनुस्त्वष्टा इष्टविष्टस्तविरो ध्रुवः। अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः। प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी। मेधावी विक्रमाक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृत्तिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभव। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः। वेदो विद्विदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजतो जेता विश्वयोनिर्पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्रमोघः शुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यः वपुः श्रीमान् मेयात्मा महदाध्रिकः। महेश्वासो महीभर्ता श्रीनिवासः शताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदिक्सिंहः सङ्घातः सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तुतात्मा सुरारिः। गुरुर्गुरुर्तमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधि। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवर्तात्मा संवृतः सम्प्रमर्दनः। अहं संवत्सको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधिग्विश्वविभुः। सद्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। अजस्तेजो धृतिर्धरः प्रकाशात्मा प्रतापनः। धृतस्पष्टाक्षरो मन्त्रश्चन्द्राशुभ्रास्करद्युतिः। अमृतांशुद्भवो भानु ससविन्दुसुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः। युगादिकृद्युगाद्वर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजेत्। इष्टो विशिष्टशिष्टेष्ट शिखिण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहु महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वशवानुजः। अपानिधिरधिष्ठानः प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः। अशोकस्तारणास्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महाधृर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः। शमयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीमान् समितञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवान्मिताशनः। उद्भवः शोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह। व्ययशायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परार्धी परमस्पृष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गनीयोऽन्ययोऽन्ययः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवस्पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्ताणुः प्रमाणः बीजमव्ययम्। अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः। अनिर्विष्णः स्तविष्टो भूधर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञः इज्यो महीज्यश्च क्रतुः शत्रः शतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरो बाहुर्विदारणः। स्वपनः स्ववशो व्यापी नैकात्मानेककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नकर्मो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सदसच्चक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमी संवस्त सिंहो भूता महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगव्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो मृतमः सोमः पुरुजितः पुरुषोत्तमः। विनयो जयः सत्यसङ्गो दशार्हः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अभो निधिरन्तात्मा महोदधि संयोतकः। अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृताकृतः। महावराहो गोविन्दः सुषेणः कनकागति। गुह्यो गम्भीरो गहनो गोप्तचक्रस्गदाधरः। वेद्याश्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधा। आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्प्रशः सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिशामा शामगः श्याम निर्वाणं भेखजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं। शुभाङ्गः शान्तिदस्त्रष्टा कुमुदः कुबलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिर्वर्ती निवर्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः सीमालोकत्रयाश्रयः। स्वक्षा स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः। विजेतात्मा विधेयात्मा शतकीर्तिछिन्नसंशयः। उदीर्णः सर्वचक्षुर्निशा शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकशोकनाशनः। अचिस्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिनिहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि। कामदेवा कामपाल कामी कान्ताकृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तभ्यस्तव प्रियः स्तोत्रं स्तुतिस्तोमारणप्रियः। पूर्णा पूर्णिता पुण्यः पुण्यकीर्तिरनामयः। मनोवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतवासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शान्तमूर्तिः शताननः। एकोनैकस्तव कं किं यदत्तः पदमुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदि। वीरः विषमः शून्यो धृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी तलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जेयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। नन्यक्रोधोद्दुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वः सप्तमेधा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशः स्थूलो गुणभन्निर्गुणोर्महान्। अनिर्धः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगीश्वः सर्वकामदः। आश्रमः श्रमणः सामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसङ्गो नियन्ता नियमो यमः। सत्त्ववानः सत्त्विकः सत्यः सत्यधर्मपरायणः। अभिप्राय प्रियाहोर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगति ज्योतिः सुरुचिर्हुतविभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः। अनिर्विष्णः सदामर्षि लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योजितशासनः। शब्दातिङ्गशब्दशः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः शमिणावरः। विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तः। श्रीर्जितर्मन्युर्भयापः चतुरग्रो गम्भीरात्मा विदुषो व्यादिशो दिशः अनादिर्भुर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्माद्र भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगा सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणः भृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिग भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तः कृद्यज्ञगुह्या मनन्नाम मनाद् एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्त्रष्टा क्षितीशा पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वाप्रहरणायुधः वनमाली गदी शारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु।